ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायाम् एककर्मकत्वस्य परिष्कारः दृष्टः। तदुत्तरकाले तत्र पर्याप्तिपदस्य सार्थक्यमपि दृष्टमासीत्। सम्प्रति विशेषणविशेष्यभावस्थले एककर्मकत्वोपपादनं कथं कर्तव्यम् इत्यंशः निरूप्यते। एवं शुक्लं घटमानय इत्यादौ शुक्लस्य घटे अभेदान्वयात् पदद्वयेन घटपदेनैव वा शुक्लगुणविशिष्टघटलक्षणात् एककर्मकत्वोपपत्तिः। शुक्लं घटमानय इत्यादि स्थूलमस्ति। तत्र विशेषणविशेष्यभावापन्नं कर्म वर्तते। शुक्लं घटम् इत्येवं घटः कर्म अस्ति, विशेषणं शुक्लरूपं तत्र श्रूयते। शुक्लरूपविशिष्टस्य घटस्य कर्मत्वम् एवमस्ति। स्थितिः पदद्वयं वर्तते, विशेषणविशेष्यभावः अस्ति इति कृत्वा। तत्र इदानीम् एककर्मकत्वं कथम् उपपादयितुं शक्यते? तत्र श्रमः भवति किल इत्येवं। कथं श्रमः इति चेत् तत्र शुक्लस्यापि कर्मत्वं प्रतीयते, घटस्यापि कर्मत्वं प्रतीयते। यतोहि विशेषणविशेष्यभावः अस्ति चेदपि साक्षात् अभेदसम्बन्धेन शुक्लपदार्थस्य घटपदार्थे अन्वयः मीमांसकैः स्वीकर्तुं न शक्यते। यतोहि प्रातिपदिकार्थस्य शुक्ल इति प्रातिपदिकस्य यः अर्थः शुक्लगुणः तद्विशिष्टः वा, तस्य शुक्लगुणविशिष्टस्य विभक्त्यर्थे एव अन्वयः। यतोहि प्रातिपदिकार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्गसङ्ख्याव्यतिरिक्त विभक्त्युपस्थिति कारणं लिङ्गसङ्ख्याव्यतिरिक्तविषयकविभक्त्युपस्थितिः विशेषतासम्बन्धेन कारणम् इत्येवं कार्यकारणभावः अन्यत्र प्रसिद्धः। तदनुसारेण शुक्लपदार्थस्य घटपदार्थेन सह अभेदान्वयः वक्तुं न शक्यते। अभेदान्वयः वक्तुं न शक्यते चेत् पुनः तत्र द्वितीयया कर्मत्वं बोधनीयं। तस्मात् शुक्लनिष्ठं कर्मत्वं घटनिष्ठं कर्मत्वम् इत्येवं कर्मत्वद्वयं जातं। कर्मत्वपर्याप्त्यधिकरणतावच्छेदकं घटत्वं शुक्लत्वम् इत्येतद्वयम् एकेन पदेन न बुध्यते इति कृत्वा एककर्मकत्वस्य भङ्गः भवति। अतः विशेषणविशेषभावस्थले कथमेककर्मकत्वम् उपपादनीयम् इति प्रश्ने सति उच्यते। तत्र इत्यादिषु स्थलेषु शुक्लस्य घटे अभेदान्वयात्, वस्तुतः अभेदान्वयात् नाम अभेदान्वय प्रतीयते, अभेदान्वयस्य अनुसारेण इत्यर्थः। तदेव तत्र अधः व्याख्याने अभेदान्वय अनुभवादित्युक्तम्। शुक्लस्य घटे अभेदेन अन्वयः अस्तीति यस्मादनुभवः अस्ति, तस्मात् पदद्वयेन घटपदे नैव वा शुक्लगुणविशिष्टघटलक्षणात्। यस्मात् तथा अनुभवः अस्ति तस्मात् द्वाभ्यामपि पदाभ्यां नाम शुक्लं घटम् इति यत् पदद्वयमस्ति, द्वाभ्यामपि पदाभ्यां शुक्लगुणविशिष्टः घटः लक्ष्यते। तत्र एतद् जातपुत्रः कृष्णकेशः अग्नीनादधीत इत्यस्मिन् स्थले जातपुत्रकृष्णकेशमिति द्वाभ्यां पदाभ्यां यथा अवस्थाविशेषविशिष्टः कर्ता लक्ष्यते, तद्वदत्रापि शुक्लं घटमित्यत्र द्वाभ्यामपि पदाभ्यां शुक्लगुणविशिष्टः घटः लक्ष्यते। अतः एकबोधविषयत्वं वक्तुं शक्यते। कथं? लक्षणाजन्य उपस्थितिः एकः बोधः, द्वाभ्यां पदाभ्यां लक्षण य अर्थः स्वीक्रियते चेत्, लक्षणया अर्थबोधः स्वीक्रियते चेत् तादृशलक्षणाप्रयुक्तः यः बोधो नाम अर्थोपस्थितिः सा एका एव वर्तते इति कृत्वा एकोपस्थितिविषयत्वं तत्र शुक्लघटत्वस्य वक्तुं शक्यते इति कर्मता पर्याप्त्यधिकरणतावच्छेदकः एकबोधविषयः अवच्छेदकीभूतः धर्मः एकबोधविषयः इत्येवम् उपपादयितुं शक्यते। अतः अनुपपत्तिर्नास्ति। अतः द्वाभ्यां पदाभ्यां तत्र तथा लक्षणा स्वीक्रियते इत्येवम्। इदं सर्वं किमर्थम्? एकबोधविषयत्व उपपादनार्थमेव। एककर्मकत्वं रक्षणीयं। तथा सति तादृश एकबोधविषयत्वं कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मस्य वक्तव्यं। तदर्थम् अयं प्रयासः अस्ति इति पदद्वयेन लक्षणात्। अथवा घटपदे नैव वा शुक्लगुणविशिष्टघटलक्षणात्,
द्वाभ्यां पदाभ्यां लक्षणा इत्याद्यपेक्षया शुक्लपदं तात्पर्यग्राहकं घटपदमेव विशिष्ट अर्थलक्षकम् इत्यपि वक्तुं शक्यते अनुभवतिर्नास्ति इति। किं नियामकम् इति चेत् तत्र घटशब्दः विशेष्यवाचकः। अतः विशेष्यवाचकपदस्यैव तत्र नियामकत्वं वक्तुं शक्यते। अन्यथा यदि शुक्लशब्दस्य लक्षणा स्वीक्रियते घटपदं तात्पर्यग्राहकम् इति यदि उच्यते तर्हि शुक्लगुणविशिष्टः घटः लक्षणीयः। सः शक्यतावच्छेदकः अनाक्रान्तः अस्ति। शक्यतावच्छेदकाक्रान्ते लक्षणा स्वीक्रियते इति वरं वा शक्यतावच्छेदक अनाक्रान्ते लक्षणा स्वीक्रियते इति वरं वा इति प्रश्ने शक्यतावच्छेदकाक्रान्ते एव लक्षणास्वीकरणं वरं। घटशब्दस्य घटत्वं शक्यतावच्छेदकं तदाक्रान्तः घटः एव तत्र शुक्लगुणविशिष्टः घटः यदि लक्ष्यते शक्यतावच्छेदकाक्रान्तः एव लक्ष्यते इति कृत्वा लाघवं भवति। तस्मात् तादृशविनिगमकम् अत्र वक्तुं शक्यते। तादृशविनिगमकस्य सद्भावात् शुक्लपदमेव तात्पर्यग्राहकं घटपदञ्च लक्षकम् इत्यपि वक्तुं शक्यते। उभयोः पदयोः लक्षणाद्यपेक्षया एकं तात्पर्यग्राहकम् अपरं लक्षकम् इत्यपि उक्त्वा समर्थयितुं शक्यते इति कृत्वा द्वितीयः पक्षः उक्तः घटपदे नैव वा। विनिगमकं किम् इत्यपि उक्तम् अतः घटपदे नैव वा शुक्लगुणविशिष्टघटलक्षणात् घटे लक्षणा विशिष्टे घटे लक्षणा स्वीक्रियते इति कृत्वा एककर्मकत्वोपपत्तिः उपपादयितुं शक्यते। एककर्मकत्वम् उपपादयितुं शक्यते। कथम् अवच्छेदकीभूतः यः धर्मः कर्मत्वपर्याप्त्यदि अधिकरणतावच्छेदकीभूतः धर्मः एकबोधविषयः वर्तते इति कृत्वा अनुपपत्तिर्नास्ति इत्येवम्। इदानीं पुनः यत्र अभेदः अस्ति तत्र कथं निरूपणीयम् इत्येवम् उक्तम्। एवम् अन्यत्रापि वस्तुतः भेदो नास्ति तथापि शब्दप्रयोगस्तथा दृश्यते कर्मद्वयं श्रूयते तत्र किं कर्तव्यम् इति उच्यते। घटं पटञ्च आनय इत्यादौ इतरेतरयोगार्थ चकाररूपतात्पर्यग्राहकानुरोधेन द्वितीयान्तपदद्वये लक्षणया तदुपपत्तिः। घटं पटञ्च आनय इत्यस्ति तद्वत् पूर्ववदत्र लक्षण इत्यादि वक्तुं न शक्यते। किमर्थं घट लक्षणा नाम पूर्व अभेदाद्यनुरोधेन तत्र पूर्वम् अभेद अन्वय अनुभवः आसीत् तद्वत् अत्र नास्ति। अतः घटाभिन्नः पटः इत्यादि वक्तुं न शक्यते। अतः अत्र कथम् इति पुनः प्रश्नः स्यात्। तदर्थं निरूपणं क्रियते। अत्र तावत् चकारः वर्तते घटं पटञ्च आनयति तत्र चकारस्य कः अर्थः इतरेतरयोगः इत्यर्थः। अतः इतरेतरयोगार्थकः यः चकारः अस्ति तादृशचकाररूपतात्पर्यग्राहकं वर्तते इति कृत्वा द्वितीयान्तपदद्वये लक्षणया तदुपपत्तिः। अत्र किं स्वीक्रियते घटपदम् एवञ्च पटपदम् आभ्याम् उभाभ्यामपि पदाभ्यां किं स्वीक्रियते लक्षणया तादृश साहित्यविशिष्टघटपटौ लक्ष्यते बुध्येते घटपटौ बुध्येते इत्येवं। द्वाभ्यामपि पदाभ्यां लक्षणा स्वीक्रियते। अत्र एकं पदं तात्पर्यग्राहकम् इत्यादि वक्तुं न शक्यते। यतोहि घटशब्दस्यापि जातिबोधकत्वं पटशब्दस्यापि जातिबोधकत्वम् अस्ति। एवं रीत्या पुनः श्रमः भवति। अतः पूर्वं तावत् घटविशिष्टशुक्लः इत्यादि न भवति शुक्लविशिष्टः घटः इत्येव वक्तव्यमासीत्। अतः पूर्वम् उपपत्तिः विनिगमकं किञ्चित् वक्तुं शक्यते। इदानीं घटविशिष्टः पटः पटविशिष्टः घटः इत्यादि न विवक्षितं साहित्यविशिष्टौ घटपटौ इत्येव विवक्षितमस्ति। तस्मात् अत्र द्वाभ्यामेव पदाभ्यां लक्षणा स्वीक्रियते। अतः द्वितीयान्तपदद्वये इत्युक्तं लक्षणया तदुपपत्तिः। लक्षणया यस्मात् साहित्यविशिष्टौ घटपटौ बुद्धौ चकाररूपतात्पर्यग्राहकः शब्दः वर्तते इति कृत्वा इतरेतरयोगार्थक चकाररूपतात्पर्यग्राहकस्य सद्भावात् द्वितीयान्तपदद्वये नाम घटपदे पटपदे प्रातिपदिकद्वये लक्षणया साहित्यविशिष्टघटपटौ बुध्येते। पदद्वये इति अस्य द्वाभ्यामपि पदाभ्यां लक्षणा तत्र स्वीक्रियते। द्वयोः अपि पदयोः लक्षणा स्वीक्रियते। एक एव लक्षणा तत्र भवति। तादृशलक्षणा अनुसृत्य एकः कश्चन तत्र बोधो भवति साहित्यविशिष्टौ घटपटौ इति।
तत्र यत् साहित्यं कर्मत्वपर्याप्त्यधिकरणतावच्छेदकं घटत्वम् अधिकरणतावच्छेदकं घटत्वं पटत्वं पर्याप्त्यधिकरणतावच्छेदकमस्ति साहित्यं तत् तादृशलक्षणाजन्य एकबोधविषयः वर्तते इति कृत्वा एककर्मकत्वम् अत्रापि उपपादयितुं शक्यते इत्यर्थः। यथा चैवं सति निमित्तद्वयस्थले उद्देशानेकत्वनिमित्तकवाक्यभेदस्य दूषकताबीजम् एककर्मकत्वभङ्गापत्तिः तथा कौस्तुभे व्यक्तम्। यथा चैवं सति एवं युष्माभिः यत्र सर्वत्र वारणं क्रियते तथा सति यत्र निमित्तद्वयं वर्तते निमित्तद्वयसद्भावे उद्देशानेकत्वनिमित्तकवाक्यभेदः स्य दूषकताबीजम् एककर्मकत्वभङ्गापत्तिः इति उच्यते। तत्र निमित्तद्वयम् इत्यस्य एवं निमित्तद्वयं भवति। निमित्तद्वयस्थले यदि राजन्यं वैश्यं वा याजयेत् स यदि सोमं बिभक्षयिषेत् इति वस्तुतः अत्र एकः द्वितीयः यदि शब्दः स्पष्टार्थः इत्येव उच्यते तावतापि कृत्वा चिन्तय इदमुदाहरणं मया उच्यते। यदि राजन्यं वैश्यं वा याजयेत् इत्येवम् अस्ति तत्र राजन्यं वैश्यं वा इति द्वितीय यदि शब्दः अत्र न ग्राह्यः तत्र अग्रे गत्वा निरूपणं क्रियते। अग्रे गत्वा नाम भाट्टदीपिकादिषु द्वितीय यदि शब्दः स्पष्टार्थः निश्चयार्थकः इत्येव उच्यते। परन्तु आदौ तावत् यदि राजन्यं वैश्यं वा याजयेत् इत्यस्ति तत्र वा शब्दः यदि निष्कास्यते तर्हि यदि राजन्यं वैश्यं वा याजयेत् तर्हि निमित्तं प्रतीयते राजन्यवैश्यकर्तृकयागः इत्येवं यागः निमित्तभूतः अस्ति। राजन्यकर्तृकयागः वैश्यकर्तृकयागः इति निमित्तद्वयं तादृशनिमित्तद्वयानुरोधेन उद्देश्यम् अनेकं तत्र ग्राह्यं भवति। राजन्यकर्तृकत्वनिमित्ते सति उद्देश्यमन्यद्भवति अनन्तरं वैश्यकर्तृकत्वस्थले च निमित्तमन्यदस्ति इति कृत्वा उद्देश्यमन्यद्भवति। अतः उद्देशानेकत्वनिमित्तकवाक्यभेदः वस्तुतः अत्र अग्रे चिन्तयामश्चेत् तत्र उद्देश्यमेकमेव अस्ति। नाम अत्र स्थितिः कीदृशी अपेक्षते यस्य एवं कृत्वा चिन्तय एकम् उदाहरणं मया उच्यते। यस्य गौः पत्नी वा यमलं जनये सः मारुतं त्रयोदशकपालं पुरोडाशं निरवपेत् इत्येवम् इदम् उदाहरणं समीचीनम् इत्यादि एतादृशमेव वाक्यमस्ति न वा इति विचारः न कर्तव्यः। उदाहरणार्थमुच्यते यस्य गौः पत्नी वा यमलं जनयेत् यस्य आहिताग्नेः यजमानस्य गौः यजमानसम्बन्धिनी या गौः वर्तते सा यदि यमलं जनयेत् इत्यस्य वत्सद्वयमुत्पादयेत् युगपत् नाम एकस्मादेव गर्भात् एककालावच्छेदनम् एकदिनावच्छेदनं यदि वत्सद्वयं भवति इति यमलोत्पत्तिर्भवति अथवा पत्नी वा यदि युगलं जनयेत् नाम तत्र एककालावच्छेदेन द्वयोः पुत्रयोः उत्पत्तिं सम्पादयेत् पत्न्याः नाम अनुसारेण न पत्न्याः अनुसारेण इति न पत्नी यदि यमलं जनयेत् इत्येवम् यजमानस्य पत्नी यदि यमलं जनयेत् अथवा यजमानस्य गौः यदि यमलं जनयेत् तर्हि मारुतं त्रयोदशकपालं पुरोडाशं निरवपेत् इत्येवं किञ्चित् वाक्यं स्वीकुर्मः। तत्र मारुतं त्रयोदशकपालं पुरोडाशं निरवपेत् इत्यस्य उद्देश्यं किम् इति तु नोक्तं। निमित्तद्वयमस्ति यस्य गौर्वा पत्नी वा यमलं जनयेत् अतः गोसम्बन्धी यमलोत्पत्तिः पत्नीसम्बन्धी यमलोत्पत्तिः इति निमित्तद्वयं। गोसम्बन्धी यमलोत्पत्तिः अस्ति चेत् तादृश यजमानसम्बन्धी गौः तदीययमलोत्पत्तिः अस्ति चेत् अपि मारुतयागः कर्तव्यः। अथवा पत्नी यजमानस्य पत्नी अस्ति सा यदि एतद् युगलम् उत्पादयेत् चेदपि एवं भवति इत्येवमस्ति। निमित्तद्वयमस्ति
निमित्तद्वयमस्ति उद्देश्यं किमपि तत्र न श्रूयते इति स्थितिः। अतः निमित्तद्वयानुरोधेन तत्र किं वक्तव्यं भवति इति चेत् उद्देश्यं भिन्नं भिन्नं। यदि गोः उत्पत्तिरस्ति पापक्षयः अन्यादृश यागानुष्ठानं कर्तव्यं। निमित्ते सति नैमित्तिकं मारुत त्रयोदशकपालादि यागानुष्ठानं कर्तव्यं। क्रियते चेत् किं फलं? पापक्षयः फलं। यदि पत्नी जनयेत् तर्हि अपि पापक्षयान्तरं फलं। निमित्तं भिन्नं भिन्नमस्ति इति कृत्वा। अतः निमित्तद्वयं वर्तते। निमित्तद्वयानुरोधेन उद्देश्यानेकत्वम् अवश्यं स्वीकार्यं। तर्हि तन्निमित्तकवाक्यभेदो भवति इति अग्रे उच्यते भाट्टदीपिकादिषु। तत्र किं दूषकताबीजम् इति चेत् एककर्मकत्वभङ्गः एव। यतोहि तत्र एतद्भवति उद्देश्यद्वयं भवति। पापक्षयः रूपमुद्देश्यद्वयं भवति इति कृत्वा तत्र दूषकताबीजम् इदमेव वक्तव्यं भवति इति। एककर्मकत्वभङ्गः एव भवति इति तथा कौस्तुभादिषु व्यवस्थाप्यते इति। तत्सिद्धं यत्र द्वितीयादिना भाव्यान्तरं भावनायाम् अन्वययोग्यमुपात्तं तत्र न धात्वर्थस्य कर्मत्वम् इति। आहत्य अन्ततो गत्वा परमपूर्वप्रक्रान्तः विषयः अस्ति धात्वर्थस्य कर्मत्व अन्वयोग्यं स्थलं किं करणत्वान्वययोग्यं स्थलं किम् इत्येवं तत्र विचारः आसीत्। यत्र द्वितीयादिना भाव्यान्तरं किञ्चित् तत्र भावनायाम् अन्वययोग्यं निर्दिष्टं भवति व्रीहीन् प्रोक्षति इत्यादिषु स्थलेषु तत्र धात्वर्थस्य कर्मत्वं न स्वीक्रियते करणत्वमेव स्वीक्रियते इत्येवं निगमनम् अत्र कृतमस्ति इति। इत्येवं मूले अस्माभिर्विचारः दृष्टः। व्याख्याने नन्वेवमपि मीमांसकमते विशेषणविशेष्ययोः उभयोरपि कारकत्वात् सविशेषणस्थले भावनायाः द्विकर्मकतापत्तिरनिवार्या इत्यत आह एवमिति निरुक्तस्थले इव इत्यर्थः। तत्र यथा पूर्वं ध्रुयजमानो वाचं यच्छतः इत्यादिषु स्थलेषु यथा वारणं कृतं तद्वदेव नाम अत्र रीत्यन्तरं भवति। वारणं तु कर्तव्यम् इत्यभिप्रायेण यथा वारणीयः अयम् अंशः इत्येवं तद्वत् अत्रापि शुक्लङ्घटमाने इत्यादावपि श्रमः अस्ति इति। अतः निरुक्तस्थले एवमित्यारब्धम्। अवतरणिका एवं दत्ता अस्ति मीमांस एवमपि अभ्रियजमानवाचयच्छतः युष्माभिर्यद्यपि परिहारः कृतः तथापि विशेषणविशेष्ययोः उभयोरपि कारकत्वमस्ति। शुक्लमपि कारकं घटः अपि कारकमस्ति। यतोहि तत्र परस्परमन्वयः न स्वीक्रियते भावनायामेव अन्वयः स्वीक्रियते इत्येवं द्वितीयादिविभक्तेः सद्भावात् भावनायामेव यद्यन्वयः स्वीक्रियते तर्हि तत्र कारकत्वम् आगतम्। अतः कारकत्वमस्ति चेत् कर्मत्वद्वयं भवति कर्मद्वयं भवति इति कृत्वा सविशेषणस्थले घटं शुक्लं घटमानि इत्यादि सविशेषणस्थले भावनायाः द्विकर्मकत्वमापद्येत तद्वारयितुं न शक्यते अनिवार्य एव अस्ति। अयं दोषः अस्ति किल भवन्मते इत्येवं वारणार्थम् एवम् इत्यारब्धम्। निरुक्तस्थले इव अध्वर्यजमानो वाचयच्छतः इत्यत्र यथा वारणं कृतं तद्वदत्रापि रीत्यन्तरेण वारणं कर्तव्यम् इत्येवम्। घटे अभेदान्वयादित्यस्य अभेद अन्वय अनुभवादिति अभेदान्वयः अभिप्रेतः इति नार्थः अभेदान्वयः अनुभवसिद्धः तदनुसारेण इत्यर्थः। पदद्वये शक्यसम्बन्धरूपलक्षणायाः अयोगादाः घटपदे नैव। द्वयोः पदयोः नाम अस्माकं शक्यसम्बन्धः इति नास्ति मीमांसकानां बोध्यसम्बन्धः लक्षणः तावतापि अवतरणिकार्थम् एवमुक्तं शक्यसम्बन्धरूपलक्षणात् द्वयोः पदयोर्न घटते इत्येतदर्थं घटपदे नैव इत्येवमुक्तम् इत्येवं लाघवाद्वा वक्तुं शक्यते घटपदे नैवेति। एकबोधविषयत्वादाः एकक्रमकत्वोपपत्तिः इति तत्र एकेन पदेन विशिष्टः घटः उपस्थाप्यते विशिष्टघटत्वं कर्मत्वपर्याप्त्यधिकरणतावच्छेदकं भवति सः एकबोधविषयः वर्तते इति कृत्वा एककर्मकत्वम् उपपादयितुं शक्यते इति। द्वितीयान्तपदसमभिव्याहारात् अन्यत्रैव विशेषणानां विशेषस्य च पृथगेव भावनायामन्वयः तत्समभिव्याहारे तु एषैव रीतिः न कोऽपि दोषः इति बोध्यम्। यत्र द्वितीयान्तपदसमभिव्याहारादन्यत्रैव नाम शुक्लेन घटेन जलमानयति इत्यदि उच्यते। शुक्लेन घटेन जलमानयति अनन्तरं शुक्ला गौः वर्तते शुक्ला गौः चरति इत्येवं किञ्चित् यदि उच्यते
तत्काले द्वितीयान्तपदसमभिव्याहारः नास्ति। द्वितीयान्तपद नाम विशेषणविशेष्यभावयोः द्वितीयान्तत्वं नास्ति इत्यभिप्रायः। अन्यत्रैव विशेषणानां विशेष्यस्य च पृथगेव भावनायामन्वयः। शुक्लेन घटेन जलमानयति इति उच्यते। शुक्लनिष्ठकर्णतानिरूपक घटनिष्ठकर्णतानिरूपक आनयनम् इत्येवं तत्र वक्तुं शक्यते। आनयनानुकूलभावना इत्यादि वक्तुं शक्यते। अतः पृथगेव भावनायां विशेषणस्य विशेष्यस्य च अन्वयः वक्तुं शक्यते। क्व द्वितीयन्तत्वं नास्ति चेत् विशेषणविशेष्ययोः यत्र द्वितीयान्तत्वं नास्ति तत्र पृथगेव अन्वयः भावनायाम् अन्वयः वक्तुं शक्यते। तत् समभिव्याहारे तु यदि विशेषणविशेष्ययोः द्वितीयाविभक्त्यन्तत्वं वर्तते तर्हि एषैव रीतिः द्वाभ्यां पदाभ्यां विशिष्टः अर्थः लक्षणीयः अथवा तत्र एतत् स्वीकार्यं विशिष्टः अर्थः लक्षणीयो वा स्यात् अथवा तत्र एकेन पदेन विशिष्टः अर्थः लक्षणीयः इत्येषैव रीतिः। दोषो नास्ति न कोऽपि दोषः इति बोध्यं। विशेषणविशेष्यभाव अनापन्नद्वितीयान्तद्वयसत्त्वे तदुपपत्तिं दर्शयति एवमिति। प्रथमतः शुक्लं घटमानयति इत्यत्र विशेषणविशेष्यभावापन्नद्वितीयान्तद्वयमासीत्। घटं पटञ्च आनयति इत्यत्र विशेषणविशेष्यभाव अनापन्नद्वितीयान्तद्वयं वर्तते इति तत्र कथं मीमांसकेन समर्थनीयम् इत्येवं वक्तुम् एवमित्यादि उक्तं तदुपपत्तिरिति एकक्रमकत्वोपपत्तिरित्यर्थः। चकाराभावे तु घटपटयोः उभयोः कर्मत्वेनान्वयः नास्त्येव इति न दोषः। यदि चकारः नास्ति घटं पटम् आनय इति तु इदं वाक्यम् अप्रमाणमेव भवति इति मीमांसकरीत्या इत्येवम्। अतः उभयोः कर्मत्वेनान्वयः नास्त्येव नैव स्वीक्रियते इत्येवम् अभिप्रायः अस्ति। नास्त्येवेति न दोषः। एवं सति भावनायाः एवं सति यथा च एवं सति निमित्तद्वयसत्त्वे इति भावनायाः एककर्मकत्वे सिद्धे सति इति एककर्मकत्वभङ्गापत्तिरेव दूषकताबीजम् इत्येवमस्ति। दूषकताबीजम् निमित्तानेकत्वे तयोर्भेदेन अनुष्ठापकत्वात् भेदेनैव भाव्याक्षेपकत्वापत्तेः निमित्तानेकत्वे तदाक्षिप्तभाव्यरूपकर्मानेकत्वप्रसङ्गः तथा च तत्प्रयुक्तवाक्यभेदापत्तिर्दूषकताबीजम् इति भावः तथा कौस्तुभे व्यक्तमिति। यदि निमित्तानेकत्वं वर्तते तर्हि प्रत्येकनिमित्तं भेदेन अनुष्ठापकम् अस्ति। पूर्वं यथा यस्य गौर्वा पत्नी वा यमलञ्जनेत् इत्यादिषु स्थलेषु भेदेन अनुष्ठापकत्वम् अस्ति। भेदेन अनुष्ठापकत्वम् अस्ति चेत् भेदेनैव भाव्याक्षेपकत्वं भवति। अतः भेदेनैव भाव्याक्षेपकत्वम् अस्ति। अतः निमित्तानेकत्वे सति तत्तन्निमित्ताक्षिप्तभाव्यानेकत्वमपि अपेक्षितं भवति इति कृत्वा कर्मानेकत्वं भवति। तथा च तत्प्रयुक्त अनेककर्मकत्वप्रयुक्तवाक्यभेदो भवति नाम एककर्मकत्वभङ्गप्रयुक्तभेदो भवति इति इदमेव तत्र दूषकताबीजम् इति भावः तथा कौस्तुभे व्यक्तमिति। कौस्तुभे क्व व्यक्तम् इति चेत् ग्रहैकत्वाधिकरणे अयं विषयः स्पष्टीकृतः अस्ति एव। तथा च भाव्यान्तरनिर्देशे धात्वर्थस्य करणत्वमेव न तु कर्मत्वम्। एककर्मकत्वनियमस्य भङ्गापत्तेः इति प्रकरणार्थमुपसंहरति तत्सिद्धमिति। तत् भावनायाः तत्त्वनियमात्। तत्सिद्धं नाम तस्मात् सिद्धमित्यर्थः। भावनायाः एककर्मकत्वनियमात् सिद्धं यत्र द्वितीयादिना भाव्यान्तरं भावनायामन्वयोग्यमुपात्तं तत्र धात्वर्थस्य कर्मत्वमित्येवं तत् सिद्धमिति तत् इत्यस्य भावनायाः तत्त्वनियमात् एकक्रमकत्वनियमात् इत्यर्थः इति। धात्वर्थस्य कर्मत्वकरणत्व अन्यतरेण अन्वयप्रयोजकस्थितिभेदः। क्व कर्मत्वेन क्व करणत्वेन इत्येवं विशेषतः इतोपि विचारः क्रियते। यत्र तु न तदुपात्तं धात्वर्थस्य च इष्टसाधनत्वं प्रमाणान्तरेण प्रमितं। यत्र तु न तदुपात्तं नाम भाव्यनिर्देशः नास्ति। भाव्यनिर्देशः नास्ति। धात्वर्थस्य च इष्टसाधनत्वं प्रमाणान्तरेण प्रमितम्। एतद्वाक्ये अतिरिक्तेन प्रमाणेन तत्र प्रमाणान्तरं नाम एतद्वाक्यातिरिक्तेन केनचित् प्रमाणेन इष्टसाधनत्वं धात्वर्थस्य अवधारितं वर्तते इत्येवं स्थितिः।
अतः प्रकृतवाक्ये भाव्यनिर्देशो नास्ति। धात्वर्थस्य च इष्टसाधनत्वम् इति अवधारितमस्ति। तर्हि तत्र स्ववाक्यविधेयगुणान्तरसत्त्वे पुनः स्ववाक्ये विधेयः कश्चन गुणः आम्नातः वर्तते चेत् तत्र धात्वर्थस्य कर्मत्वमेव, यथा दध्ना जुहोति इति। अत्र भाव्यान्तरनिर्देशः नास्ति। तत्र द्वितीयान्ततया वा चतुर्थ्यन्ततया वा कामपदघटिततया वा भाव्यान्तरनिर्देशः नास्ति। धात्वर्थस्य होमस्य इष्टसाधनत्वं प्रमाणान्तरेण ज्ञातम्। अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्येन प्रकृतस्य धात्वर्थस्य होमस्य इष्टसाधनत्वं गृहीतमस्ति। किञ्च तत्र वाक्ये दध्ना जुहोति इति वाक्ये विधेयः गुणः वर्तते। दध्ना इति दधिरूपगुणः तत्र श्रुतः अस्ति इति कृत्वा धात्वर्थस्य कर्मत्वमेव तत्र स्वीक्रियते इत्येवं, यथा दध्ना जुहोति इत्यादौ। न चैवं जिह्वा जुहोति इत्यादौ जुहोतेः सकर्मकत्वात् कर्मान्तरावश्यं भावेन भावनायाः द्विकर्मकत्वापत्तिः। इदानीं यदि एतदुच्यते किम् इति, जुहोति धातोः सकर्मकत्वमस्ति। सामान्यतः लौकिकवाक्यं यदि एवं चिन्तयामः, घृतं जुहोति इत्येवम् उच्यते चेत् तत्र घृतं जुहोति धातोः धात्वर्थस्य कर्म भवति इत्येवं। तर्हि अस्य धातोः सकर्मकत्वम् इष्यते। जुहोति धातोः सकर्मकत्वम् इष्यते। तर्हि इदानीं जुह्वा जुहोति इत्येवं प्रयोगः वर्तते। जुह्वा जुहोति इति इत्येतादृश तत्र अस्मिन् प्रयोगे जुह्वाः करणत्वमेव वक्तव्यं, कर्मत्वं वक्तुं न शक्यते इत्येवमस्ति स्थितिः। यतोहि होमं प्रति जुहुः करणं भवति, कर्म न भवति। तत्र दध्ना जुहोति इति किमर्थं त्यक्तम् इति चेत्, तृतीया च होश्छन्दसि इति अस्ति तत्र सूत्रं, कर्मणि द्वितीया तृतीया च होश्छन्दसि इति किञ्चित् सूत्रमस्ति। तादृशसूत्रस्य कः अर्थः इति चेत्, कर्मणि वेदे छन्दसि वेदे कर्मणि बोधनीये तृतीया विभक्तिरपि भवति इत्यर्थः। तस्मात् दध्ना जुहोति इत्यस्मिन् स्थले तत्र दधि जुहोति कर्मबोधने तृतीया अपि भवति। तर्हि तद् दधि एव होमस्य कर्म इति कदाचित् वक्तुं शक्यते। अतः दध्ना जुहोति इति त्यक्तम्। यतोहि दध्नः धात्वर्थं प्रति कर्मत्वमपि वक्तुं शक्यते, कारणत्वमपि वक्तुं शक्यते। क्रियाजन्यफलाश्रयत्वं दध्नः अस्ति, क्रियाकरणत्वमपि वक्तुं शक्यते। अतः दध्ना जुहोति इति उदाहरणं त्यक्त्वा जुह्वा जुहोति इत्युदाहरणं स्वीकृतम्। जुह्वाः धात्वर्थजन्यफलाश्रयत्वं नास्ति, धात्वर्थहोमजन्यफलाश्रयत्वं न वर्तते इति कृत्वा कर्मत्वं कथञ्चिदपि वक्तुं न शक्यते, करणत्वमेव अङ्गीकार्यम् इत्येवम्। अतः दध्ना जुहोति इति वाक्यं त्यक्त्वा जुह्वा जुहोति इति वाक्यान्तरम् उपात्तम्। तत्र तृतीया च होश्छन्दसि इति न प्रवर्तते। वस्तुतः जुह्वाः कर्मत्वाभावात् धात्वर्थजन्यफलाश्रयत्वं नास्ति इति कृत्वा, अतः जुह्वाः करणत्वमेव अस्ति इत्येवं स्थितिः। तृतीया च श्रूयते, करणत्वमेव अस्ति, कर्मत्वं वक्तुं न शक्यते। तर्हि जुहोति धातोः सकर्मकत्वमस्ति, अन्यत्र तथा क्लिप्तमस्ति। सकर्मकत्वमस्ति चेत् अवश्यं कर्म किञ्चित् तद् कर्मणा केनचित् भाव्यमस्ति, भाव्यं। तर्हि तत्र कर्मान्तरं किञ्चित् नोपात्तं जिह्वा जुहोति इत्यस्मिन् स्थले। अतः कर्मान्तरम् अवश्यं किञ्चित् अपेक्षते। भावनायाः तर्हि द्विकर्मकत्वं स्यात्। यतोहि
जुहोतेः यत् कर्म तत्र जुह्वा किं जुहोति इति चेत् जुह्वा घृतं जुहोति इति किञ्चित् स्वीकुर्वन्तु। तर्हि तत्र अत्र पूर्वं यदुक्तं धात्वर्थस्य कर्मत्वेन अन्वयः। तर्हि धात्वर्थः अपि भावनायां कर्म वर्तते। एवञ्च धात्वर्थस्य यत् कर्म घृतादिकं तदपि भावनायाः कर्म वर्तते इति कृत्वा भावनायाः द्विकर्मकत्वं स्यात् किल इति शङ्का। तत्र अवश्यं कर्मान्तरं वक्तव्यं। यतोहि सकर्मज्जुहोतिधातोः सकर्मकत्वमस्ति इति कृत्वा कर्मान्तरं किञ्चित् वक्तव्यं। कर्मान्तरमुच्यते चेत् धात्वर्थोऽपि कर्मत्वेन अन्वेति। धात्वर्थस्य यत् कर्म तदपि भावनायां कर्मत्वेन अन्वेति इति यदि उच्यते तर्हि भावनायाः द्विकर्मकत्वम् आपद्यते किल। एवं दोषः भवेत् किल इति प्रश्नः तत्र उच्यते। सकर्मकस्यापि भावाख्याते इव कर्म अविवक्षोपपत्तेः। यथा पचति इति सकर्मकः धातुः अस्ति पचति तत्र ओदनं पचति इति भवति। ओदनः पच्यते इति कर्मणि प्रयोगे भवति। परन्तु कर्म अविवक्षायां सत्याम् ओदनस्य पच्यते इति भावे प्रयोगोऽपि भवति इति पूर्वं निरूपितम्। सकर्मक अकर्मक सकर्मकत्व निरूपणकाले सकर्मकत्व अकर्मकत्वयोः सामान्यतः निर्वचनं यदा कृतमस्ति अविवक्षाविरवहिष्ठ कर्माकाङ्क्षाधातुत्वम् इत्येवं रीत्या यदा निर्वचनादिकं कृतमस्ति तदभावः अकर्मकत्वम् इत्येवं रीत्या निर्वचनं यदा कृतं तत्काले उक्तमासीत् ओदनस्य पच्यते इति अकर्मकः अकर्मकत्वे कर्म अविवक्षायां सत्यम् ओदनस्य पच्यते इति भवति। तद्वदत्रापि वक्तुं तत् कथम् इति चेत् अविवक्षायां सत्यं कर्मणः विवक्षा न भवति धातोः इति। अतः सकर्मकस्यापि धातुः पचति इति धातोः भावाख्याते यथा कर्म अविवक्षायां सत्यां भावाख्याते प्रयोगो भवति तद्वदत्रापि जुहोतेः कर्म अविवक्षा भावाख्याते यथा कर्म अविवक्षा भवति कर्म अविवक्षायां यथा भावाख्यातमिति न क्षन्तव्यः भावाख्याते यथा कर्मणः अविवक्षा तद्वदत्रापि जुहोति इत्यस्मिन् स्थलेपि कर्मणः अविवक्षा इत्येवं वक्तुं शक्यते। अतः अत्र जुहोतेः कर्मणः जुह्वा जुहोति इत्यस्मिन् स्थले कर्मणः विवक्षा नास्ति इति कृत्वा अविवक्षायां सत्यं पुनः कर्मान्तरं किञ्चित् अपेक्षते इति निर्बन्धः नास्ति। तस्मात् धात्वर्थः एव भावनायां कर्मत्वेन अन्वेति इत्यवश्यम् अङ्गीकार्यम् अनुपपत्तिर्नास्ति इति। तर्हि आहत्य किं जातं यत्र भाव्यान्तरनिर्देशः निर्देशो नास्ति धात्वर्थस्य इष्टसाधनत्वं प्रमाणान्तरेण भ्रमितं वाक्ये गुणश्च यदि श्रूयते गुणान्तरं यदि वर्तते चेत् दध्नाजुहोति इत्यादिषु स्थलेषु धात्वर्थस्य कर्मत्वमेव इत्युक्तम्। एतादृशेऽपि विषये यदि तृतीयान्तनामधेयश्रवणं तदा करणत्वमेव। एतादृशेऽपि विषये नाम भाव्यनिर्देशो नास्ति भाव्यान्तरनिर्देशो नास्ति धात्वर्थस्य इष्टसाधनत्वं प्रमाणान्तरेण प्रमितं वाक्ये विधेयान्तरगुणः अपि वर्तते इतोपि तृतीयान्तनामधेयश्रवणमपि वाक्ये अस्ति आहत्तंशचतुष्टयं तदा धात्वर्थस्य करणत्वमेव। यथा समेदर्शपूर्णमासाभ्यां यजेत अत्र भाव्यान्तरनिर्देशः नास्ति धात्वर्थस्य यागस्य दर्शपूर्णमासयागयोः धात्वर्थस्य इष्टसाधनत्वं दर्शपूर्णमासाभ्यां सर्वकामो यजेत इत्यनेन वाक्येन गृहीतमस्ति। वाक्ये विधेयगुणान्तरसत्त्वमप्यस्ति समदेशः अस्ति परन्तु तत्र तृतीयान्तनामधेयं वर्तते दर्शपूर्णमासाभ्याम् इति। तस्मात् तत्र दर्शपूर्णमास तृतीयान्तनामधेयश्रवणमस्ति इति कृत्वा यागस्य करणत्वेनैव अन्वयः कर्मत्वेन अन्वयः नास्ति समे दर्शपूर्णमासाभ्यां यजेत इति उच्चैः प्रवर्गेण प्रवृणक्ति इति। अत्रापि भाव्यान्तरनिर्देशः नास्ति इष्टसाधनत्वं प्रमाणान्तरेण ज्ञातमस्ति कस्य प्रवृञ्जनस्य
प्रवृञ्जनं नाम तप्ते तादृश घृते एतत् स्थापनं क्षीरादिस्थापनं प्रवृञ्जनमित्युच्यते। तस्यैव संज्ञा प्रवर्ग्य इत्यादि। अत्र इष्टसाधनत्वं अत्र ज्योतिष्ठोमाङ्गत्वेन अनुष्ठानं क्रियते इति कृत्वा ज्योतिष्ठोमाङ्गत्वमस्ति। पुरस्तादुपसतां प्रवर्गेण प्रवृणक्ति इत्यत्र कालविधानं वर्तते इति कृत्वा उपसत् समभिव्याहारात् ज्योतिष्ठोमाङ्गत्वम् अस्य सिद्ध्यति प्रवर्ग्यस्य। अतः ज्योतिष्ठोमाङ्गत्वेन प्रवर्ग्यस्य इष्टसाधनत्वं गृहीतमस्ति। सो वाक्ये विधेयगुणान्तरमपि वर्तते उच्चैः इति स्वरः, तथापि तृतीयान्तनामधेयश्रवणमस्ति प्रवर्ग्येण इत्येवम् अभेदः अस्ति। प्रवर्ग्यं प्रवृञ्जनम् एकमेव अस्ति। अतः तादृशनामधेयश्रवणमस्ति इति कृत्वा धातुरथस्य करणत्वेनैव अन्वयः इत्येवम् इति। यत्र तु तादृशगुणश्रवणाभावः तत्र धात्वर्थस्यैव कर्मत्वेन प्रयोजनान्तरार्थम् अनुवादः यथा विद्वद्वाक्ययोः। इदानीं पुनः अन्यत् उच्यते। एतद् उपादानं नास्ति। किम् उपादानं नास्ति? भाव्यान्तरोपादानं नास्ति। धात्वर्थस्य च इष्टसाधनत्वं प्रमाणान्तरेण प्रमितं। स्ववाक्ये विधेयगुणान्तरं किञ्चित् नास्ति। यत्र तु तादृशगुणश्रवणाभावः तत्र धात्वर्थस्यैव कर्मत्वेन प्रयोजनान्तरार्थम् अनुवादः यथा विद्वद्वाक्ययोः इति। एवं विद्वान् पौर्णमासीं यजते, य एवं विद्वान् अमावास्यां यजते। तत्र तृतीयान्तनामधेयश्रवणमपि नापेक्षते, गुणः अपि नापेक्षते। तृतीयान्तनामधेयश्रवणाभावः गुणस्यापि यदि अभावः इत्येवम् इति वर्तते चेत् तर्हि धात्वर्थस्य कर्मत्वेन अन्वयः। किमर्थं? प्रयोजनान्तरसिद्ध्यर्थमित्येवम्। तत्र समुदायसिद्धिः प्रयोजनम् इत्येवं। प्रयोजनान्तरार्थं नाम प्रयोजनान्तरं समुदायसिद्धिः, तदर्थं धात्वर्थस्य कर्मत्वेन अनुवादः स्वीक्रियते। कर्मत्वेन अन्वयमुक्ता तदनुवादकत्वं वाक्यं तदनुवदति इत्येवम् अंशः तत्र स्वीकृतः अस्ति। अतः धात्वर्थस्यैव कर्मत्वेन प्रयोजनान्तरार्थमनुवादः इत्येवं यथा विद्वद्वाक्ययोः। तदभावे तु तनूनपातं यजति इत्यादौ कर्मान्तरमेव करणत्वेन इत्याद्याकरे व्यक्तं। तदभावे प्रयोजनान्तरं किञ्चित् यदि वक्तुं न शक्यते चेत् तत्र पुनः अत्रापि भाव्यान्तरनिर्देशः नास्ति। इष्टसाधनत्वं धात्वर्थस्य प्रमाणान्तरेण न प्रमितमस्ति। विधेयगुणान्तरं किञ्चित् नास्ति। प्रयोजनान्तर अपि उन्नेतुं न शक्यते। अतः तत्र कर्मान्तरमेव करणत्वेन तनूनपातं यजति इत्यत्र यागसामान्यस्य इष्टसाधनत्वं प्रमितं चेदपि प्रयोजनान्तरार्थमनुवादः इत्यादि वक्तुं न शक्यते। अतः अत्र कर्मान्तरमेव तनूनपातं यजति इत्यस्मिन् स्थले समिद्यागाद्यपेक्षया भिन्नमेव कर्म तत्र करणत्वेन अन्वेति इत्येवम् अवश्यम् अङ्गीकार्यम् इत्येवमस्ति अत्र स्थितिः। यत्र तु न इष्टसाधनत्वं प्रमितं स्ववाक्ये च उद्भिदादिवत् न वा तृतीयान्तनामधेयश्रवणं यथा सोमेन यजेत अग्निहोत्रं जुहोति इत्यादौ तत्र स्ववाक्ये इष्टविशेष अनवगमेपि विधिबलेन भावनायाः इष्टभाव्यकत्वावगमात् इष्टसामान्यस्यैव तत्र भाव्यत्वम् अङ्गीकृत्य धात्वर्थस्य करणत्वमेव इत्येवम्। अन्या स्थितिः इष्टसाधनत्वं पूर्वं गृहीतमासीदित्येवं स्वीकृत्य विचारः कृतः अत्र। धात्वर्थस्य च इष्टसाधनत्वं प्रमाणान्तरेण प्रमितमिति। इदानीम् उच्यते इष्टसाधनत्वं प्रमाणान्तरेण न प्रमितम्।
यत्र तु न इष्टसाधनत्वं प्रमितम्। अन्येन वा केनचित् प्रमाणेन इष्टसाधनत्वादिकं न गृहीतम्। स्ववाक्ये उद्भिदादिवत् तृतीयान्तनामधेयश्रवणं नास्ति। उद्भिदा यजेत पशुकामः इत्यादौ तत्र तृतीयान्तनामधेयश्रवणमपि नास्ति। तथा सोमेन यजेत अग्निहोत्रं जुहोति इति। तत्र सोमेन यजेत इत्यत्र इष्टसाधनत्वं न गृहीतम्। अनन्तरं तृतीयान्तनामधेयमपि किञ्चित् नास्ति। सोम इति शब्दः नामधेयं न भवति। अनन्तरम् अग्निहोत्रं जुहोति इत्यस्मिन् स्थलेपि तृतीयान्तं नामधेयं नास्ति, इष्टसाधनत्वं न गृहीतम्। इदम् उत्पत्तिवाक्यमस्ति। यद्यपि अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यस्ति एव, परन्तु तत् एतद्वाक्योत्तरकालिक उत्तरकाले तद्वाक्यं चिन्तनीयं भवति इति कृत्वा प्रकृते तद्विचारयितुं न शक्यते। अतः तृतीयान्तनामधेयश्रवणं यत्र न भवति, यथा सोमेन यजेत अग्निहोत्रं जुहोति इत्यादि, तत्र स्ववाक्ये इष्टविशेष अनवगमेपि यद्यपि भाव्यान्तरं किञ्चित् अत्र न निर्दिष्टं, भाव्यान्तरनिर्देशोऽपि नास्ति, तथापि इष्टविशेषः अत्र नावगम्यते। तथापि विधिबलेन भावनायाः इष्टभाविकत्वावगमात् विधिः, विधेः प्रवर्तनारूपिणी रूपः विधिः, प्रवर्तकत्वम् अपेक्षते। प्रवर्तकत्वं कदा भवति यदि तत्र पुरुषाणां प्रवृत्तिर्भवति, प्रवर्तकत्वं वक्तुं शक्यते। पुरुषाणां प्रवृत्तिः कदा भवति? इष्टसाधनत्व ज्ञानमस्ति चेत् प्रवृत्तिर्भवति। इष्टसाधनत्वज्ञानं कदा भवति? वस्तुतः इष्टसाधनत्वं तत्र वर्तते चेत्, तर्हि इष्टसाधनत्वं कदा भवति? इष्टं किञ्चित् फलादिकं तत्र अस्ति चेत्। अतः अवश्यं कश्चन तत्र इष्टः फलादिकम् उत्पद्यते इति वक्तव्यं, तत् साधनत्वं धात्वर्थस्य अस्ति इति वक्तव्यं। तत्काले एव तदीयज्ञानं पुरुषस्य सम्भाव्यते, प्रवृत्तिः सम्भाव्यते, प्रवर्तकत्वं विधेः सम्भाव्यते। अतः विधिबलेन भावनायाः इष्टभाव्यकत्वं तत्र अवसीयते। अतः किं तदिष्टम् इति जिज्ञासायां विशेषतः अवधारणं न भवति। अतः सामान्यमेव स्वीक्रियते। इष्टसामान्यं किञ्चित् स्यात् इत्येव। इष्टसामान्यस्यैव तत्र भाव्यत्वम् अङ्गीकृत्य धात्वर्थस्य करणत्वमेव स्वीक्रियते इत्येवम्। अतः सोमेन यजेत इत्यत्र धात्वर्थस्य करणत्वेनान्वयः, अग्निहोत्रं जुहोति इत्यत्रापि धात्वर्थस्य करणत्वेनैव अन्वयः। अग्निहोत्रम् इत्यत्र द्वितीय, तर्हि अत्र द्वितीय अस्ति, नामधेयं द्वितीयान्ततया श्रूयते, तर्हि तत्सामानाधिकरण्यात् धात्वर्थस्य कर्मत्वं वक्तव्यं किल इति चेत्, अग्निहोत्रम् इत्यत्र द्वितीयापि करणत्वार्थिका एव इति साम्प्रदायिकः। तत्र द्वितीयायाः करणत्वे लक्षणा स्वीक्रियते। द्वितीया परं तत्र साध्यत्व अनुवादः, असिद्धस्य करणत्वं नोपपद्यते इति कृत्वा अर्थतः लभ्यमानं यत् साध्यत्वं तद् अनूद्यते, द्वितीयया अनूद्यते, करणत्वं च लक्ष्यते इत्येवमस्ति अत्र स्थितिः। साम्प्रदायिकाः इति पक्षः निरूपितः मूले। व्याख्यानं धात्वर्थस्य कर्मत्वेन अन्वयस्थलानि दर्शयति। यत्र त्विति कर्मत्वेन कोऽन्वयः भवति प्रादौ, यत्र तु न तदुपात्तम् इत्यादि। तत् भावनायाम् अन्वययोग्यं यत्र तु न तत् उपात्तं, तत् नाम भावनायाम् अन्वययोग्यं भाव्यान्तरमिति। भाव्यान्तरनिर्देशो नास्ति। धात्वर्थस्य च इष्टसाधनत्वं प्रमाणान्तरेण प्रमितम् इति द्वितीया स्थितिः। धात्वर्थस्य होमादेः इष्टसाधनत्वं स्वर्गादिरूप इष्टसाधनत्वं, स्वर्गादिरूपं यदिष्टं तत्साधनत्वं प्रमाणान्तरेण, अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादि प्रमाणान्तरेण।
न गृहीतमस्ति इत्येवं प्रमाणान्तरेण गृहीतमपेक्षते इति स्थितिः। अनन्तरं स्ववाक्ये विधेयगुणान्तरसत्त्वम् इत्येवं गुणान्तरसत्त्वे इत्यस्ति। दध्यादिरूपगुणान्तरसत्त्वे इत्यर्थः। यदि भावनायाम् अन्वययोग्य भाव्यान्तरं यदि किञ्चित् वर्तते तर्हि तदेव कर्मत्वेन अन्वेति धात्वर्थस्य कर्मत्वं वक्तुं न शक्यते। अतः भाव्यान्तरं किञ्चित् नापेक्षते। यदि धात्वर्थस्य इष्टसाधनत्वं न गृहीतं तर्हि करणत्वेनैव अन्वयः स्यात्, यथा सक्तून् जुहोति इत्यादौ। अतः तत्र इष्टसाधनत्वेन अवधारणं नापेक्षते। यदि कश्चन गुणः न स्यात् तर्हि पुनः कर्मत्वेनैव अन्वयः एतत् सिद्ध्यर्थम् इत्येवं पूर्वं यथा पौर्णमासी एवं विद्वान् पौर्णमासी यजते इत्यादौ यथा भाव्यान्तरनिर्देशो नास्ति, धात्वर्थस्य इष्टसाधनत्वं गृहीतं, गुणान्तरं नास्ति, अतः धात्वर्थः कर्मत्वेन अन्वेति प्रयोजनान्तरार्थम् इत्येवम् उक्तमासीत् तद्वत् भवेत्। अतः गुणान्तरसत्त्वमपि अपेक्षते इत्येवम्। दध्ना जुहोति इति दध्ना होमं भावयेदिति तदर्थः तद्वाक्यार्थः। न चैवं जिह्वा जुहोति एवम् इत्यस्य तादृशे स्थले धात्वर्थस्य कर्मत्वाङ्गीकारे जिह्वा जुहोति इत्यत्र धात्वर्थस्य यदि कर्मत्वम् अङ्गीक्रियते तर्हि धात्वर्थस्यापि किञ्चित् कर्म अस्ति, तदपि भावनायां कर्म भवति चेत् भावनायाः द्विकर्मकत्वम्। सकर्मकत्वादिति जुहोतेः सकर्मकत्वमस्ति। यत्तु तन्त्ररत्ने तन्त्रसारन्यायसुधयोश्च जुहोतेः अकर्मकत्वमुक्तं तन्न। तत्र तन्त्ररत्ने वा भवतु तन्त्रसारे वा भवतु न्यायसुधायां वा भवतु तत्र पार्थसारथिमिश्रैः भट्टसोमेश्वरैश्च जुहोतेः अकर्मकत्वम् उक्तमासीत् तद् न युज्यते। किमर्थं हुतः अहुतः पर्यावर्तते इत्यादौ कर्मणि निष्ठादर्शनेन जुहोतेः अकर्मकत्व असिद्धेः। हुतः अहुतः पर्यावर्तते इत्येवं वर्तते, तर्हि तत्र कर्मणि निष्ठादर्शनमस्ति, हुतः अहुतः इत्येवम्। हुतः इति जुहोति धातोः कर्मणि निष्ठा नाम क्तप्रत्ययः, तक्तवतु निष्ठा इत्येवं क्तप्रत्ययः अस्ति। क्तप्रत्ययः कर्मणि वर्तते, तर्हि यदि जुहोतिः अकर्मकः तर्हि तत्र पुनः कर्मणि निष्ठा दर्शनं नैव उपपद्यते। अतः तत्र सकर्मकत्वम् अङ्गीकर्तुं शक्यते। अतः जुहोतेः अकर्मकत्वं न सिद्ध्यति इति। तथा दृष्ट्वा निष्ठान्तप्रयोगं दृष्ट्वा सकर्मकधातोरेव तथा कर्मणि क्तप्रत्ययः भवति इत्येवम् उक्त्वा जुहोतेरपि सकर्मकत्वमस्ति इति वक्तुं शक्यते। इतोपि तत्र भावेपि उपपद्यते इत्यादि इति उच्यते, युक्त्यन्तरं तत्र प्रदर्श्यते। होः कर्मणि तृतीया चकारा द्वितीया च स्यात् इत्यर्थकेन तृतीया च होश्छन्दसि इति सूत्रकारपाणिनिव्यवहारेण तस्य सकर्मकत्व अवगतेश्च। होः नाम जुहोतेः धातोः इत्यर्थः। तृतीया च होः छन्दसि इत्यस्ति। होः नाम जुहोति धातोः कर्मणि तृतीया, तृतीया च छन्दसि, कर्मणि तृतीयापि स्यात्। यतोहि एतस्मात् पूर्वं तृतीया च होश्छन्दसि इत्यस्मात् पूर्वं कर्मणि द्वितीया इति सूत्रं वर्तते। तस्मात् कर्मणि इत्यनुवर्तते इति। अतः कर्मणि तृतीया चकारात् द्वितीया, तृतीया च इत्यस्ति, चकारात् द्वितीया अपि भवति। नाम होः जुहोति धातोः छन्दसि कर्मणि बोधनीये तृतीया द्वितीया च विभक्ति
यथा योग्यं भवति इत्येव। तृतीया वा स्यात् द्वितीया वा स्यात्। चकारः नाम तत्र आकार तृतीया वा द्वितीया वा भवति इत्येव। इति सूत्रकारे पाणिनिव्यवहारः अस्ति कर्मणि होः इत्येवम्। अतः अस्य धातोः सकर्मकत्वमेव इत्येवं निर्णयः भवति। स्पष्टं चेदं सम्मार्गाधिकरणे कौस्तुभे अत्र अयं विचारः स्पष्टीकृतः अस्ति। अत्र कर्मान्तरावश्यं भावेन इत्युक्तं। कर्मान्तर निरुक्तरीत्या धात्वर्थस्य कर्मत्वं धातोः सकर्मकत्वनिर्वाहाय तदतिरिक्तकर्मणः अवश्यं भावादित्यर्थः। धात्वर्थस्य कर्मत्वमिति स्थितिः कर्मान्तरमिति किमर्थमुच्यते इति चेत् धातुः सकर्मकः अस्ति। तर्हि धातोः धात्वर्थस्य कर्म किञ्चित् भवति इति तदभिप्रेत्य कर्मान्तरमेवम् इत्युक्तं। तस्य समाधानमुच्यते सकर्मकस्यापि धातोः भावाख्याते इव इत्यादि कर्म अविवक्षोपपत्तेः इति मूले अस्ति। अत्र धात्वर्थस्य कर्मत्वमेव, परन्तु द्वितीयस्य कर्मणः अविवक्षणात् एककर्मकत्वोपपत्तिरिति भावः। धात्वर्थः कर्म एव भवति, परन्तु धात्वर्थस्य यत् कर्म तस्य विवक्षा न क्रियते इति कृत्वा एककर्मकत्वम् उपपादयितुं शक्यते इति भावः। अविवक्षायां दृष्टान्तः प्रदर्श्यते भावाख्याते इव इति। तण्डुलं पचति चैत्रः इति प्रयोगे पचिः सकर्मकः। तण्डुलं पचति इति अस्ति, अतः पचिः धातुः सकर्मकः। तत्र कर्मणः अविवक्षया तस्य अकर्मकत्वात् भावे लः सिद्ध्यति पच्यते चैत्रेण इत्येवम्। चैत्रेण पच्यते इत्येव। तत्र ओदनः इति न भवति। ओदनः इत्युच्यते चेत् कर्माकाङ्क्षा अस्ति, तर्हि कर्मणि प्रयोगो भवति। भावे प्रयोगे ओदनस्य चैत्रेण पच्यते इति भवति इति तद्वदिति भावः। एतदपवादस्थलमाह एतादृशेऽपि विषये। एतदपवादं नाम पूर्वं यः अंशः निरूपितः यत्र तु न तदुपात्तमित्याद्यारभ्य यन्निरूपितं तस्य अपवादः। एतादृशेऽपि विषये यदि तृतीयान्तनामधेयश्रवणम् इति। समेदर्शपूर्णमासाभ्यामित्यत्र भाव्यान्तरं नोपात्तम्। आहत्य स्थितिचतुष्टयम् अपेक्षते। भाव्यान्तरं नोपात्तम्, इष्टसाधनत्वम् अवधारितं, गुणान्तरसत्त्वमप्यस्ति, तृतीयान्तनामधेयमप्यपेक्षते। तत् प्रदर्श्यते। समेदर्शपूर्णमासाभ्यामित्यत्र भाव्यान्तरं नोपात्तम्। यागस्य दर्शपूर्णमासाभ्यां स्वर्गकामो यजयते इति प्रमाणान्तरेण स्वर्गरूप इष्टसाधनत्वं भ्रमितमस्ति। समदेशरूपगुणः स्ववाक्ये उपात्तः अस्ति इत्येवम् अंशत्रयम् अस्ति। तृतीयान्तनामधेयमप्यस्ति दर्शपूर्णमासाभ्याम् इति तृतीयान्तनामधेयमप्यस्ति। अतः अत्र धात्वर्थस्य करणत्वेनैव अन्वयः, न तु कर्मत्वेन। विशेषमाह तृतीयान्तेति। तृतीयान्तनामधेयश्रवणम् इत्येवम्। करणत्वमेवेति तन्नामकेन यागेन इष्टं भावयेदिति तदर्थः। वाक्यस्य अर्थः उच्चैः प्रवर्गेणेति। उच्चैस्तुं गुणः तप्ते घृते पयः प्रक्षेपः प्रवृञ्जनं तद् यस्मिन् कर्मणि विद्यते सोऽयं प्रवर्ग्यः। प्रवृञ्जनं तप्ते घृते पयः प्रक्षेपः एव प्रवृञ्जनमिति। तादृशप्रवञ्जनं यस्मिन् कर्मणि वर्तते सः प्रवर्ग्यः। सः कर्मविशेषः यथा सम्पद्यते तथा प्रवृञ्जनं कुर्यादिति तदर्थः। उच्चैः प्रवर्गेण प्रवृणक्ति इत्येवम्। तत्रापि तृतीयान्तनामधेयमस्ति इति कृत्वा धात्वर्थस्य कर्मत्वं धात्वर्थस्य करणत्वमेव इत्येवम्। तस्यापि अपवादस्थलमाह यत्रत्विति। प्रयोजना यत्र तु तादृशगुणश्रवणाभावः इत्येवम्। प्रयोजनान्तरार्थमनुवादः इति। विद्वद्वाक्यस्थ लडन्तयजिना प्रकृतत्वात् आग्नेयादयः त्रयः एव तत्तत्कालयोगिनः पूर्णमास्यमावास्येति नामधेयवशादनूद्यन्ते। तत्प्रयोजनञ्च यजिना अनेकोपादानात् समुदायद्वयसिद्धिः। प्रयोजनान्तरार्थं प्रयोजनान्तरं नाम किमत्र प्रयोजनान्तरमस्ति इति अत्र निरूप्यते। विद्वद्वाक्यस्थ लडन्तयजिन य एवं विद्वान् पौर्णमासी यजते इति लडन्त यजिः अस्ति। तादृशयजिन प्रकृतत्वात् आग्नेयादयस्त्रयः एव। तत्र
दर्शपूर्णमासप्रकरणे इदं वाक्यमस्ति इति कृत्वा प्रकरणप्राप्ताः प्रकृताः ये आग्नेयादयः त्रयः यागाः प्रकृतत्वादेव अनूद्यन्ते तत्तत्कालयोगिनः। यतोहि पौर्णमासी यजते इत्यत्र पूर्णमासकालश्रुतः अस्ति इति कृत्वा पूर्णिमाकालः येषां यागानाम् अवधारितः ते यागाः एव अत्र अनूद्यन्ते इति वक्तव्यम्। अतः आग्नेयादयस्त्रयः एव तत्तत्कालयोगिनः पूर्णमास्यमावास्येति एवं विद्वान् पौर्णमासी यजते एवं विद्वान् अमावास्यां यजते इत्यत्र तत्तन्नामधेयवशादनूद्यन्ते। तत्र पौर्णमासी यजते अमावास्यां यजते इति नामधेयमस्ति। अतः तादृशनामधेयवशात् यत् नामधेयं तद्वाक्ये श्रुतमस्ति तादृशकालसम्बन्धिनः एव तत्र बुध्यन्ते इति त्रयः यागाः तत्र विद्युद्वाक्ये प्रत्येकं बुध्यन्ते इत्येवम्। किमर्थम् एवं त्रयाणां यागानां तत्र बोधः का अपेक्षा अस्ति? यतोहि उद्देशविधेयभावो नास्ति, लडन्तयजुरेव अस्ति। तत्प्रयोजनञ्च यजिना अनेकोपादानात् समुदायद्वयसिद्धिः। सामान्यतः मीमांसकानाम् एवं भवति, एकेन पदेन अनेकेषां यदा उपस्थितिर्भवति तत्र साहित्यं बुध्यते इत्येव। अतः अत्र समुदायः बुध्यते एकेन पदेन उपादानात् समुदाय अतः एवं विद्वान् पौर्णमासी यजते इत्यत्र यजिना त्रयाणां यागानाम् उपादानमस्ति इति कृत्वा एकः समुदायः अवधारितः। एवं विद्वान् अमावास्यां यजते इत्यत्र तत्रत्येन यजिना अन्ये त्रयः यागाः अवधारिताः वर्तन्ते इति कृत्वा तत्रापि समुदायः अवधार्यते, समुदायः बुध्यते। आहत्य द्वाभ्यां वाक्याभ्यां समुदायद्वयम् अवधारितं भवति इति। समुदायस्यापि किं प्रयोजनम् इत्यग्रे उच्यते। तत्र समुदायसिद्धिः कथम् इति प्रदर्श्यते। यथा अनेकेषां वृक्षाणाम् एकदेशस्थितानां वनम् इत्येकपदेन उपादानात् एकप्रतीतिविषयत्वात् समुदायसिद्धिः तद्वत् प्रकृतेऽपि। समीचीनः दृष्टान्तः दर्शितः। एकस्मिन्नेव देशे अनेके वृक्षाः वर्तन्ते। एकस्मिन्नेव देशे नाम सामान्यतः समीपे इत्यर्थः। एकदेशस्थितानाम् अनेकेषां वृक्षाणां वनम् इत्येकेन पदेन उपादानात् यथा वृक्षाणां समुदायः अस्ति इति अवगम्यते तद्वत् अत्र यजेत पौर्णमासी यजते अमावास्यां यजते इत्यत्र एकेन पदेन अनेकेषां यागानाम् उपादानमस्ति इति कृत्वा तेषां यागानां समुदायः बुध्यते इत्येव। तद्वत् प्रकृतेऽपि समुदायबोधः वक्तुं शक्यते। समुदायबोधस्य किं प्रयोजनम् इति चेत् तस्याः अपि प्रयोजनं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति फलवाक्ये आग्नेय उपांशयाज अग्निशोमीय आग्नेय सान्नाय्य ऐन्द्राग्नानां षण्णामेव यागानां फलसम्बन्धसिद्धिः इत्येवम्। यस्मादत्र पुनः समुदायद्वयम् उपदिष्टमस्ति अतः तेषामेव फलसम्बन्धः, अन्येषां फलसम्बन्धो नास्ति इत्येवम्। तेन कालसम्बन्धरहितानां समिदादियागानां न तत्फलसिद्धिः स्पष्टं चेदं पौर्णमास्यधिकरणे भाट्टदीपिकायां। कालसम्बन्धरहितानां समिधो यजति इत्यत्र कालसम्बन्धो नास्ति। अतः समिदादियाग येषां कालसम्बन्धो नास्ति तेषां यागानां तत्र फलसम्बन्धः न भवति इत्येवं वक्तुं समुदाय द्वयं वस्तुतः एवमुच्यते। दर्शपूर्णमासाभ्याम् इत्यत्र द्वित्वमस्ति। द्वित्ववशम् आग्नेययागस्यैव किं स्यात् फलसम्बन्धः स्यात्। वस्तुतः आग्नेययागद्वयमस्ति। आग्नेयः यदाग्नेयोष्टाकपालः अमावास्यायां पौर्णमास्याञ्च अच्युतो भवति इत्यत्र अमावास्या पौर्णमासी कालः श्रुतः इति कृत्वा तत्र तादृश उत्पत्तिवाक्ये ईषत् विरुद्धकालः श्रुतः अस्ति इति कृत्वा तेन वाक्येन यागद्वयं विधीयते इति। विधीयमानयोः यागयोः भेदः अस्ति। अतः अमावास्ये आग्नेययागः पूर्णिमायामनुष्ठीयमानः आग्नेययागः अन्यः, अमायामनुष्ठीयमानः आग्नेययागः अन्यः इत्येव निश्चयः अस्ति। तर्हि तादृश यागद्वयं वर्तते। तस्य पूर्णमासकालसम्बन्धोऽप्यस्ति अमावास्याकालसम्बन्धोऽप्यस्ति, द्वित्वमपि प्रसिद्ध्यति। अन्यथा येषां कालसम्बन्धः अस्ति तेषां द्वित्वं नास्ति। येषां द्वित्वमस्ति आघार
आज्यभागयोः द्वित्वमस्ति, परन्तु कालसम्बन्धः नास्ति। कालसम्बन्धः द्वित्वम् इत्येतदुभयम् आग्नेयागस्य वर्तते इति कृत्वा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र द्वित्वं श्रूयते। तस्मात् कालसम्बन्धोऽपि श्रूयते, द्वित्वमपि श्रूयते दर्शपूर्णमासाभ्याम् इति। तस्मात् तादृशद्वित्वकालसम्बन्ध इत्येतदुभयान्यथानुपपत्य आग्नेययोः एव फलसम्बन्धः स्यात्। तद्वारणार्थं समुदाय द्वय पूर्वं यद् अवधारितम् तादृशसमुदायद्वयावधारणेन आग्नेययोरेव फलसम्बन्धः इति न भवति। किमर्थं? यस्मात् समुदायद्वयम् अवधारितं तर्हि द्वित्वं तेन समुदायद्वयं सिद्धं, द्वित्वं समुदायनिष्ठं द्वित्वमपि सिद्धमस्ति। इदानीं तर्हि दर्शपूर्णमासाभ्याम् इत्यत्र विद्यमानं द्वित्वं समुदाय अभिप्रायेण वर्तते। तर्हि समुदायाभिप्रायेण द्वित्वमस्ति, समुदायाभिप्रायेण बहुत्वं लक्षयितुं शक्यते इत्येवम् अभिप्रेत्य तत्र षण्णां यागानां फलसम्बन्धः इत्येवम्। षण्णामेव यागानाम् अन्येषां फलसम्बन्धो नाम षण्णामपि फलसम्बन्धो भवति, केवल आग्नेयोः फलसम्बन्धः इति नास्ति इत्येवम् अंशः तत्र द्योतनीयः। अतः समुदायद्वयसिद्धेः प्रयोजनं वक्तुं शक्यते इति अयमंशः एकः सञ्जातः। यथा विद्वद्वाक्ययोः इति दृष्टान्तः तत्र उच्यते, दर्शपूर्णमासयोः य एवं विद्वान् पौर्णमासी यजते य एवं स यावदुक्थेन उपाप्नोति तावदुपाप्नोति, य एवं विद्वान् अमावास्यां यजते स यावदतिरात्रेण उपाप्नोति तावदुपाप्नोति इति वाक्यद्वयं श्रुतं दर्शपूर्णमासयोः। एवं रीत्या पौर्णमासी यागं करोति एवं रीत्या उक्त्यक्रतुना यावत् फलं प्राप्नोति, यावत् फलं प्राप्यते तावत् फलं पौर्णमासी यागेन लभ्यते इति एकम्। एवं रीत्या यः अमावास्यायागं करोति अतिरात्रयागेन यावत् फलं लभ्यते तत्सर्वम् अमावास्यायागेन लम्भयितुं शक्यते इत्येवम् इति वाक्यद्वयमस्ति। इदमेव विद्वद्वाक्यमिति। तत्र यदाग्नेयोष्टाकपालोमावास्यानां पौर्णमास्यं जाच्युतो भवति इत्यादिभिः श्रुतपौर्णमासीकालसम्बन्धाः आग्नेय उपांशयाज अग्निशोमीयाः पौर्णमासी वाक्येन, श्रुत अमावास्यकालसम्बन्धाः आग्नेय सान्नाय्य सान्नाय्य ऐन्द्राग्नाः अमावास्यवाक्येन च अनूद्यन्ते। इत्येवम्। अत्र पौर्णमासी यजते अमावास्यां यजते इत्यत्र केशं केशम् अनुवादः इति। यदाग्नेयः इत्यादिभिः श्रुतपौर्णमासीकालसम्बन्धः, अत्र आग्नेयवाक्ये पौर्णमास्याम् इति वाक्यमस्ति इति कृत्वा पौर्णमासीकालसम्बन्धः श्रुतः। अनन्तरम् अग्निशोमीयवाक्येपि पौर्णमासीकालसम्बन्धः अस्ति, पौर्णमासे प्रायच्छन् इत्येवम्। अग्निशोमीयमेकादशकपालं पूर्णमासे प्रयच्छन् इति वर्तते। तत्रापि उत्पत्तिवाक्ये पूर्णमासीकालसम्बन्धः श्रुतः। उपांशयाज मन्त्र यजति इत्यत्रापि अर्थवादे पौर्णमासकालः वर्तते। अतः तत्र पौर्णमासीकालसम्बन्धाः येषां श्रुताः वर्तन्ते ते बहुव्रीहि। श्रुताः पौर्णमासीकालसम्बन्धाः येषां ते श्रुतपौर्णमासीकालसम्बन्धाः भवन्ति। के? आग्नेय उपांशयाज अग्निशोमीय। एते पौर्णमासी वाक्येन अनूद्यन्ते। य एवं विद्वान् पौर्णमासी यजते इति इत्यत्र तेषाम् अनुवादः भवति। अनन्तरं श्रुत अमावास्या कालसम्बन्धः आग्नेय। अत्र पुनः आग्नेयवाक्ये अमावास्यायाम् इत्यमावास्या कालश्रुतः। ऐन्द्रं दध्यमावास्यायाम् ऐन्द्रं प्रजः अमावास्याम् इत्यत्र सान्नाय्यवाक्ये विधायकवाक्येऽप्यमावास्या कालः अस्ति, ऐन्द्राग्नवाक्येऽपि तथा। अतः तत्र श्रुतः अमावास्यकालसम्बन्धः येषां ते श्रुतामावास्यकालसम्बन्धः बहुव्रीहि। के? आग्नेय सान्नाय ऐन्द्राग्नाः। ते यागाः अमावास्यवाक्येन च अनूद्यन्ते। एवं विद्वान् अमावास्यां यजते इत्यत्र एतेषां त्रयाणां यागानां तत्र अनुवादः अस्ति इति। न तत्र अभ्यासात् कर्मभेदः। पौर्णमासी यजते अमावास्यां यजते इत्यत्र अनन्यपरविधिपुनश्रवणमस्ति, पौर्णमासी कालोऽपि प्राप्तः इत्येवम् अनन्यपरविधिपुनश्रवणमस्ति इति कृत्वा कर्मभेदः इति नाङ्गीकार्यम्। अनन्यपरविधिपुनश्रुतेः अभावात् नास्त्येव, यतोहि समुदायः अतिरिक्तः उच्यमानः अस्ति।
कालः यद्यपि प्राप्तः, समुदायः न प्राप्तः। अतः समुदायपरत्वे अङ्गीकृत्य अन्यपरविधिपुनःश्रुतिरेव वर्तते इत्येव। अन्यपरत्वञ्च अत्र उपपादितमेव समुदायद्वयसिद्धिरूपम् इत्यन्यत्र विस्तरः इति। एतदपवादस्थलमाह तदभावेत्विति। तनूनपातयजति इति मूले उदाहर्तुं तदभावे प्रयोजनान्तरं किञ्चिदुन्नेतुं न शक्यते चेत् इत्यादावित्यादिपदेन समिधो यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति इत्येतेषां ग्रहणं। तनूनपातं यजति इत्यादौ इत्यस्ति। इदम् आदिशब्देन गृहीतुं शक्यते इदं सर्वं। कर्मान्तरमेव इति। कर्मान्तरमेव नाम प्राकृतकर्मापेक्ष्य कर्मान्तरं। पञ्चकृत्वः अनन्यपरे यजि विधिपुनःश्रवणरूपात् अभ्यासात् कर्मभेदः इत्यर्थः। अत्र अनन्यपरविधिपुनःश्रवणमस्ति, अतः अभ्यासः अस्ति, अभ्यासात् कर्मभेदः अत्र सिद्ध्यति इति। पञ्चकृत्वः यजति, समिधो यजति, तनूनपातं यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति इति पञ्चवारं विधेः यजति इति विधेः पुनः पुनः श्रवणमस्ति इति कृत्वा अनन्यपरत्वमपि विधेर्वर्तते इति कृत्वा अभ्यासात् कर्मभेदः अत्र सिद्ध्यति, तदाह करणत्वेन इति। यागेन इष्टं भावयेदिति तदर्थः इति आकरे व्यक्तम्। आकरे नाम द्वितीयाध्याये द्वितीयपादे द्वितीये अभ्यासाधिकरणे अयं विषयः स्पष्टीकृतः अस्ति इति अत्र इदं जातं। यत्र तु न इष्टसाधनत्वं प्रमितम् इति पुनः अन्या स्थितिः। प्रमितं प्रमाणान्तरसिद्धं न। उद्भिदादिवत् यथा मत्वर्थलक्षणाभयात् उद्भिच्छब्दस्य कर्मनामधेयत्वं सिद्धान्तितं तद्वन्नास्ति। तृतीयान्तनामधेयं किञ्चिन् न वर्तते इति स्थितिरपेक्षते। तत्र निरुक्तस्थले भावनायाः विधिसह सहकृतायाः भावनायाः यत्र तु तत्र स्ववाक्ये इष्टविशेष अनवगमेऽपि विधिबलेन भावनायाः इत्येवमस्ति। अतः विधेः प्रवर्तकत्वान्वयान्यथानुपपत्त्या आह इष्टभाव्यकत्वमिति। विधिवशात् तत्र किं सिद्ध्यति, एतद् इष्टभाव्यकत्वं सिद्ध्यति। अयमंशः प्रवर्तकत्वमस्ति, प्रवर्तकत्वञ्च प्रवृत्तिं विना नोपपद्यते, प्रवृत्तिश्च इष्टसाधनताज्ञानं विना नोपपद्यते, इष्टसाधनताज्ञानार्थम् इष्टभाव्यकत्वं प्रवृत्तेः अपेक्षते इत्येवम् इति। तत्र भाव्यत्वम् इष्टसामान्यस्यैव तत्र भाव्यत्वम् अङ्गीकृत्य इत्येवमस्ति तत्र भावनायाम् इत्येवम्। नाम सोमेन यागेन इष्टं भावयेत् इति इत्येवं सामान्यतः तत्र अर्थः भवति। इष्टं भावयेदिति तदर्थः भवति। तत्र पूर्वम् एवमेव भवति। अग्निहोत्रशब्दस्य तत्प्रख्यशास्त्रात् कर्मनामधेयत्वेऽपि तृतीयान्तत्वाभावात् धात्वर्थस्य करणत्वमेव। अग्निहोत्रं ज्योति इत्यस्ति। अत्र इष्टसाधनत्वं प्रमाणान्तरेण न प्रमितं, गुणान्तरं न श्रूयते। अग्निहोत्रं ज्योति इत्यस्ति, अतः तत्प्रख्यशास्त्रात् कर्मनामधेयत्वमस्ति। द्वितीयान्तशब्दः अस्ति तथापि तृतीयान्तत्वं नास्ति, तथापि धात्वर्थस्य करणत्वमेव अङ्गीक्रियते, यतोहि इष्टसाधनत्वं न गृहीतमस्ति इति कृत्वा। सोमेन इत्यस्य तृतीयान्तत्वेपि नामधेयत्वाभावात् तत्रापि करणत्वमेव। एकं किञ्चित् करणमस्ति सोमेन इति, तथापि तत् तृतीयान्तमस्ति चेदपि नामधेयं नास्ति, धात्वर्थस्य इष्टसाधनत्वं न गृहीतम्, अतः तत्रापि धात्वर्थस्य करणत्वमेव। सोमपदे मत्वर्थलक्षणायां तदभावेव मत्वर्थलक्षणा, अत्र मत्वर्थलक्षणायाम् इति मत्वर्थलक्षणा इति युज्यते इति भाति। सोमपदे मत्वर्थलक्षणा तदभावेव धात्वर्थस्य करणत्वमेव। अत्र एवं स्यात्, मत्वर्थलक्षणायां सत्यां तदभावेव सोमपदे मत्वर्थलक्षणा भवतु मा वा भवतु उभयथापि धात्वर्थस्य करणत्वमेव। प्राचीनपदे प्राचीनमतेन मत्वर्थलक्षणा, नवीनमते मत्वर्थलक्षणा नास्ति, उभयथापि धात्वर्थस्य करणत्वमेव।
अग्निहोत्रनामकेन होमेन इष्टं भावेदिति द्वितीयवाक्यस्य अर्थः। प्रथमवाक्यस्य सोमेन यागेन इष्टं भवेदिति वाक्यस्य अर्थः उक्तः। द्वितीयवाक्यस्य अर्थः अत्र वाक्यार्थानुसारेणाः अग्निहोत्रमिति द्वितीयापि द्वितीयापि कर्मत्व करणत्वार्थिका इत्येवं साम्प्रदायिकः इति सुपां सुपो भवन्ति इति व्यत्ययानुशासनेन आनुशासनिकी लक्षण इत्याह करणत्वलक्षणा वा इत्येवम् साम्प्रदायिकाः सुपां सुपो भवन्ति छन्दसि एकं सुप अन्यस्मिन् सुपरथे भवति इत्येवं साम्प्रदायिकाः साध्यत्वाभिधायिनी द्वितीया साधनत्वमेव लक्षयति इति वदन्तः पार्थसारथिमिश्रप्रभृतयः मीमांसकाः एवं तत्र वदन्ति इत्येवं निरूपणं कृतम्। तदुत्तरकाले एतेषु स्थलेषु अग्निहोत्रं जुहोति इत्यादिषु स्थलेषु धात्वर्थस्य कर्मत्वमप्यङ्गीकर्तुं शक्यते इति मतं निरूप्यते। तत् अग्रिमकक्षायां पश्यामः। नमस्कारः।